नमो नमः। मम विषय अस्ति अद्यस्य जनतंत्रवादः। जनतंत्र शासनस्य प्रारंभः। वैदिकं वांगमयम् अनुसिल्यते चेत् तरहि दृग्गोचरताम् आयाति यद् राजतंत्र शासनेन समवेव लोकतंत्र शासनमपि वैदिक काल प्राचरत्। ऋग्वेदे राज्ञो निर्वाचनस्य वर्णनं प्राप्यते। अथर्वेदे अपि राज्ञो निर्वचनस्य जनतायाः समर्थनस्य आवश्यकताश्च वर्णनम् उपलभ्यते। विशो न राजानं वृणानः ऋग्वेदः। त्वां विशो वृणतां राज्याय अथर्वेदः। विश्वस्त्वा सर्वा वाञ्छनन्तु अथर्वेदः। यजुर्वेदे अस्फुटमेव महतो जना जनराज्यस्य द्विवारम् उल्लेखो विधीयते महते जनराज्याय यजुर्वेदः। राज्ञा परामर्शदात्री रूपेण सभा समिति नाम्नयो परिषदो वर्णनमपि प्राप्यते। सभा च माम समितिश्चावतां प्रजापतेर्दुहितरौ संविधाने। यजुर्वेदे राष्ट्रपते कर्तव्य रूपेण जनतंत्र संरक्षणम् विश्वहित संरक्षण स्वराज्य संरक्षण च निर्दिश्यते। जनभृतस्थता राष्ट्रदा राष्ट्रम में दत्ता। विश्वभृतस्थ राष्ट्रदा राष्ट्रम में दत्ता। स्वराजस्थ राष्ट्रदा राष्ट्रमुपस्मै दत्ता। यजुर्वेदस्य एकः मंत्र अस्ति एवं सुकरमेतद् अभिधात्म यद वैदिक कालादेव जनतंत्र शासन विधि प्रवर्तते। सांप्रातम् विंशति शताब्द्याम जनतंत्र जनतंत्रस्योदय आधुनिक रूपेण संलक्ष्यते। एतादृश्रित्यैव अमेरिका इंग्लैंड जर्मनी फ्रांस रूसादि देशेषु जनतंत्र प्रचरति। किं नाम जनतंत्र? जनानां लोकानां प्रजानां वा तंत्रम शासनम जनतंत्रम इत्यविधीयते। जनतंत्रस्य बह्व्यः परिभाषा उपलभ्यन्ते। तत्र अमेरिका देश राष्ट्रपति अब्राहम लिंकन महोदय कृता परिभाषा प्रथिता तमा हृदयाचा। जनतंत्रम जनतायाः शासनम जनता द्वारा संचालितम जनता जनहितार्थ च भवति। यानी इट इज ए गवर्नमेंट ऑफ द पीपुल बाय द पीपुल एंड फॉर द पीपुल एंड ऑफ द पीपुल। कहने का तात्पर्य जनता का शासन जनता के द्वारा जनता के लिए बनता है। शीले महोदय लक्ष्यते यत् तद् प्रजातंत्रम जनतंत्रम वा कथ्यते यत्र सर्वस्यापि लोकस्य शासने भागो भवति। डायसी महोदयस्तु लक्ष्यति यत्र प्रजातंत्रम यत्र शासनसूत्रम राष्ट्रस्य बृहत्तर लोकस्य निपतति। डेमोक्रेसी इज द गवर्नमेंट इज द विच द एवरीवन हैज ए शेयर। सीले डेमोक्रेसी इज द फॉर्म ऑफ द गवर्नमेंट इज विद द विच द गवर्निंग बॉडी इज द कंपैरेटिवली ए लार्ज फ्रैक्शन ऑफ द इंटायर नेशन। लोकतंत्रस्य वैशिष्ट्यम् लोकतंत्रम् तंत्र शासनस्य सूत्रम् लोकायत्तम् भवति। लोकतंत्रे जननिर्वाचिता शासनसूत्रम् गृह्णन्ति। यद्यपि लोकहितम् न सम्पाद्यते जनमनोनुकूलम् च न कार्यम् निष्पाद्यते तर्हि च आगामिनि निर्वाचने पदच्युताः क्रियन्ते। एवं जनविश्वासम् आवाप्ता एव जनप्रतिनिधिस्तत्र शासनम् विदधाति। जनप्रतिनिधि शासनत्वादेतद् उत्तरदायित्वपूर्णं शासनं भवति। प्रतिमानवं भेदभावात् समानत्वम् अत्रोरिक्रियते। अत्र जनो न साधन मात्रम् अपि तु साध्यमेव। जनहितार्थमेतत् शासनं लोकहस्तेषु प्रभुत्वशक्तेः सत्तायाः प्रजायाः प्राधान्यम्। अत्र नागरिकेभ्यः सामाजिकी राजनीतिकी आर्थिकी च स्वतंत्रता भवति। अत्र मानव बंधुत्वं जनसहयोग भावना च निर्वाच्यत्वेन निर्दिश्यते। अस्य तंत्रस्य वयस्क मतदानाधिकार प्रमुखं वैशिष्ट्यं। मतदानाधिकार लाभेन लोकेषु उत्तरदायित्व भावना जागर्ति।
अत्र विधान सभादिभ्यो निर्वाचनमपि प्रामुख्यं भजते। जन निर्वाचिता लोका विधान सभाया संसदश्च प्रतिनिधित्वं अलंकुर्वन्ति। जाति धर्म वर्गादि भेद भावात् सर्वधर्म जात्यादि हित संरक्षण जायते। निर्वाचन पद्धत्या अनिवार्यत्वेन राजनीति दलानां उद्भवोज्जायते। अत्र लोकमतस्य जनमतस्य वा प्राधान्यं भवति। जनमतेव शासन परिवर्तनं विधातुं प्रभवति। तत्र स्थानीयमेव स्वराज्यमपि स्थाप्यते, यथा ग्राम पंचायत, जिला परिषद, नगरपालिकादयः स्थानीय स्वराज्य संस्था एव सन्ति। स्थानीयं स्वराज्यं प्रजातंत्र शासन पद्धति मूलं सर्वेषां लोकानां शिक्षणं विद्योपार्जनं चात्र अनिवार्यत्वे नापद्यते। आर्थिकी समानता चापि प्रजातंत्र आधार रूपेण गण्यते। प्रजातंत्र पद धार्ते लाभावैशिष्ट्यं च अत्र राज्यपेक्षया व्यक्तेर महत्तम व्यक्तिक विकासस्य च पूर्णाधिकारो लभ्यते। राज्यमत्र साधनं जनो अत्र साध्यश्च। अतो व्यक्तेः स्वातन्त्र्यं भाषणे लेखने विचाराभिव्यक्तो चात्र पूर्णं स्वातन्त्र्यम्। ईदृशं स्वातन्त्र्यं लोकहित घातकं न बघातकं न भवितुर्मर्हति। विविधा क्रान्तयोः जनशोषणेन अत्याचारादि विवा अत्याचारादिर्भीर्वा प्रादुर्भूता। अत्र स्वाभिमत प्रकाशन स्वातंत्र्यात्ना रक्तमयी क्रांति संभाव्यते। अत्र शिक्षा विषये सार्वजनिक सुविधाया जनानां शिक्षितं सार्वजनिक कार्यस्य अभिरुचि बौद्धिक विकास स्वावलंबन च प्राप्यते। अत्र समानाधिकारत्वात् कस्याचिद् वर्गस्य शोषणं न संभवति। प्रतिनिधिनां निर्वाचनात् कुशल शासनं भवति। निर्वाचने जनमतस्य प्राधान्यात् निर्वाचित प्रतिनिधिनां नैतिकं महत्तम आशास्यते। लोका एव शासका इत्येवं रूपेण लोकेषु स्वाभिमानोदयः। जनतंत्र शासनस्य किमपि दोषाः अपि सन्ति। जनतंत्र शासनस्य केचन दोषाः अपि संलक्ष्यते। सिद्धांत रूपेण जनतंत्रवादः सर्वोत्तमः, परं व्यवहारे न तथा सुखावह। सिद्धांत व्यवहारयो सर्वत्र वैषम्यावेक्षणात् व्यवहारे परीक्षिता एते गुणा दोष रूपेण परिणमन्ते। वर्तमान जनतंत्रं क्षुधायै दुखावाप्तये कष्ट सहनार्थं च स्वातन्त्र्यं। समाजे मूर्खानां बाहुल्याद मूर्खराज्यमेतत् व्याधिष्यते। प्लेटो महोदयो लोकतंत्र शासनं मूर्खशासनं मनुते। तमेव लोके सात्विका गुणिनश्च न तथा लोकप्रिया, यतः धूर्ताः प्रवञ्चकाश्च। ते धनादिना जातिवादिना संप्रदायवादेन च लोकान् प्रातार्य प्रतिनिधित्वं भजन्ते। एत एवमेतत् तन्त्रम् अयोग्यानां वञ्चकानां च शासनं सञ्जायते। धनादिना मतानां क्रयाणात् जनस्वातन्त्रस्य विनाशत्वैद भवति। भाषणादि स्वातन्त्र्याद् धूर्ता वञ्चकाश्च स्वार्थसाधनाय राजनीतिकीम् अशान्तिं जनयन्ति। जनतन्त्रे विदुषां समादरा भवात् कलानां साहित्यस्य विज्ञानस्य तथा विकासो अवरुध्यते। स्वार्थसाधनाय विविधानां दलानां समुद भवोद्भवन्ति। तथा च दलगतराजनीति समाश्रयाणात् नैतिकं वातावरणं प्रदुष्यति। निर्वाचनेषु मतलाभाय धनस्य बहुधा रूपयोगो दृश्यते। मतमेतद् न विकाशवादेनापि आनुकूल्यं धत्ते। अत्र बुद्धेः कर्तृत्वम् उपाश्यते अपाश्य अङ्गानामेव कर्तृत्वम् अनुशिष्यते। अत्र विदुषां नेतृत्वभावान् समन्यात्मिका समुन्नति संभाव्यते। जनतन्त्रे जनतायाः शिक्षित्वम् अनिवार्यं, स्वाधिकारं कर्तव्यं च। प्रति जनतायाः शिक्षित्वम् अनिवार्यं, स्वाधिकारं कर्तव्यं च। प्रति जनतायाः जागरूकता अभिष्यते। लोकेषु तादृशी जागरूकता स्यात्,
यथा वंचकाः धूर्ताः आचारहीनाश्च न प्रतिनिधित्वं प्रापणीयुः शासनकर्मणि योग्या दक्षस्तस्त विषय निष्णाता एव नियुक्ताः स्युः राजनीतिकं जागरणमपि लोके सभिष्यते सहकारितायाः सामाजिक समरसतायाः सहयोगस्तैकस्त्व स्तैकत्वस्य देशभक्तिश्च लोकेषु प्रचुरः प्रचारः स्यात् राजनीतिक दलानाम सैद्धांतिकम आचार मूलकम च संगठनम स्यात् न तो जाति धर्म संप्रदाय क्षेत्रम वादः इत्यादि मूलकम लोकेषु सद्भावना यास्तथा विध उदयः स्याद तथा दीनानाम शोषणम धन दानेन मत्क्रयानादिकं च न प्रवर्तते धनेन मत्क्रयेण क्रयणे तु धनानि नामेतद् वैतत् शासनं प्रवर्तिष्यते लोकस्तदा अनुशासनीय यथा ते मताधिकारस्य पूर्णरूपेण सदुपयोगेन कर्युः आचारवतां गुणाज्ञानानां विज्ञानमेव च निर्वाचनेन जनतंत्रं साफल्यम् आवक्तुं प्रभवति वाल्यादेव अस्माकं वालानां मनः देशभावनया पूरणीया प्रत्येकं प्रसंगे प्रति अस्तरमपि तत् प्रवर्तेत तथा क्रियते चेदेव अग्रे देशभक्त प्रजासु अपेक्षिता मूलगुणः तेषु रूढाः भवन्ति यदि अस्माभिः एवं कर्तुं न शक्यते तर्हि राष्ट्रनिर्माणं न शक्यते तादृशस्य स शिक्षणस्य अभावे राष्ट्रीयता देशभक्ति पुनर्निर्माणम् इत्यादयः विषयाः सर्वे केवलं शब्दाः भवन्ति नमो नमः जयतु संस्कृतं वदतु संस्कृतं सुंदरी च सरला च मधुरा च एषा भाषा आगच्छन्तु आगच्छन्तु आस्वादयन्तु संस्कृतेन संस्कृतेन वदतु संस्कृतेन